श्रीगुरुवायुरपाशरणं दशकं नाल योगाभ्यासं योगसिद्धिं कल्यतां मम कुरुष्वतावती कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रु तुष्टिमाप्नुया ब्रह्मचर्यदृढदाधिभिर्यमैः आप्लवातिनियमैश्च पाविदाः कुर्महे दृढममी सुखासनं पङ्गजात्यमभिवा भवत्पराः तारमन्तरनुचिन्त्यसन्दं प्राणवायुमभियम्यनिर्मलाः इन्द्रियाणि विषयादथापकृत्यास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिदे प्रयत्नदो धारये खिषणा मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रदाम् उद्वहेम भवदं घ्रिचिन्दकाः विस्फुटावयवभेदसुन्दरं त्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामगे ध्यानयोगनिरदास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी उन्मिषन्मधुरता हृदात्मना सान्द्रमोदरसरूपमादरं ब्रह्मरूपमयि देवभासदे तस्स तस्समास्वदनरूपिणी स्थितिम् समाधिमयि विश्वनायका आश्रिदा पुनरदा परिच्युदौ आरभेमहि जनादिगम् इत्थमभ्यसननिर्भरो लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिदां गदाः सञ्जरेम स्वसमाधिविजये दुयः पुनः मं शुमोचरसिगक्रमेण वा योगवैश्यम् अनिलं षडाश्रयैः उन्नयत्यज लिङ्गदेहमभिसन्ध्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुदुगीदुमूर्धः सार्थमेव करणैर्निरीयते अग्निवासरवळक्षपक्षदैः उत्तरायणजुषाज दैवैः प्रापितोरिविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थिदोऽधमहरालये यदा शेषवक्त्रदखनोष्मणाद्यदे इयदे भवदुपाश्रयस्तदा स्वेथस पदमदपुरैव वा तत्र वा तव पतेऽथवा वसन् मुक्तदा स्वेच्छया खलु पुरा विमुच्यते जगदण्डमोजसा तस्य जक्षिदिपयो महो निलद्यो महत्प्रगतिसप्तकावृदिः तत्तदात्मकतया सुखी यादि ते पदमनावृतं विभो अर्चिरादिगदिमीदृशी व्रजन् विच्युतिं न भजते जगत्पदे सच्चिदात्मगभवद्गुणोदयान् उच्चरन्दमनिलेश पाहि मां श्रीगुरुवायुरपाशरणम्